हृदय कमल मध्ये राजितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानन्दमूर्तिं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः। मास्टरस्य चिंता तन्निवारणं च तथा एव वदन् परमहंसः वरण्डस्य पश्चिमभागान्तमागत्य तत्र स्थितवान्। तस्य समीपे मास्टरः स्थितः अस्ति। विवेकवैराग्ये असम्पाद्य भगवन्तं प्राप्तुं न शक्यते इति परमहंसः तदा तदा वदन्नेव भवति। मास्टरः विवाहितः अस्ति, अतः सः स्वस्य का गतिः इति चिन्तयन् अस्ति। तस्य वयः 28 वर्षाणि। सः महाविद्यालये आङ्ग्लविद्याभ्यासं कृतवान् अस्ति। सः विवेकवैराग्ययोः अर्जनं नाम कामकाञ्चनत्यागः वा इति चिन्तयन् अस्ति। मास्टरः श्रीरामकृष्णं, पत्नी यदि त्वं मां सम्यक् न सम्पश्यन्नसि अहम् आत्महत्यां करोमि इति वदति तर्हि तदा किं करणीयम्? श्रीरामकृष्णः गंभीरस्वरेण, भगवतः साक्षात्काराय पत्नी प्रतिबंधं करोति चेत् सा त्यक्तव्या। सा आत्महत्यां वा करोतु किमपि करोतु, भगवत् साक्षात्कार प्रतिबंधक पत्नी अविद्यास्वरूपिणी स्त्री। इदानीं भृशं चिन्तामग्नः मास्टरः एकत्र भित्तिम् अवलम्ब्य स्थितवान् अस्ति। नरेन्द्रादिभक्ताः साश्चर्यं किञ्चित् कालं मौनेन सन्ति। परमहंसः सहसा मास्टरस्य समीपे आगत्य तस्य कर्णे यस्य हृदये भगवद्भक्तिः अस्ति तस्य पत्न्यादयः सर्वे तस्य वशे आगच्छन्ति। हृत्पूर्वकभगवद्भक्तिः यस्य अस्ति तस्य पत्नी अपि क्रमशः भगवदभिमुखा भवत्येव। यदि पतिः उत्तमः अस्ति तर्हि भगवत्कृपया पत्नी अपि उत्तमा भवत्येव इति अवदत्। एतद्वचनं मास्टरस्य चिन्ताग्नेः उपरि जलं क्षिप्तम् इव अभवत्। सः एतावत् पर्यन्तम् अवश्यं चेत् सा आत्महत्यां करोतु, तदर्थम् अहं किं करवाणि इति भावयन् आसीत्। सांसारिकप्रवृत्तिमतां मुक्तिविषये मास्टरः श्रीरामकृष्णं, संसारः अतीव भयङ्करः। श्रीरामकृष्णः भक्तान्, अतः एव चैतन्यदेवः नित्यानन्दम् अनुज शृणु सांसारिकप्रवृत्तिमद्भ्यः जीवेभ्यः मुक्तिलाभः नास्त्येव इति अवदत्। भगवत्साक्षात्कारप्राप्त्यनन्तरं संसारे अपि निर्भीत्या भवितुं शक्यते।
अन्यस्मिन् दिने परमहंसः मास्टरम् एकान्ते उक्तवान् आसीत्, शुद्ध भगवत भक्तिः नास्ति चेत् मुक्तिः नैव लभ्यते, अतः तदा तदा निर्जन प्रदेशे वसता साधनं कृत्वा शुद्ध भक्तिः अर्जनीया। यदि शुद्ध भक्तिः अर्जिता भवति तर्हि मुक्तिः भगवत साक्षात्कारः लभ्यते। भगवत साक्षात्कार प्राप्तेः अनन्तरं संसारे अपि निर्भीत्या भवितुं शक्यते। चैतन्यदेवस्य गृहस्थभक्ताः अपि आसन्, ते केवलं नाममात्रेण संसारे आसन्, संसारे ते अनासक्ताः आसन् इति। देवालये नैवेद्यस्य अर्पणानन्तरं मङ्गलारात्रिकम् अभवत्। इदानीं शयनोत्सवः भवितुमस्ति। नहबत्खानातः मङ्गलारात्रिकम् आश्रूयमाणमस्ति। परमहंसः भोजनार्थम् उपविष्टः अस्ति। नरेन्द्रादिभक्ताः अपि परमहंसस्य समीपे एव उपविश्य भगवतीप्रसादं स्वीकुर्वन्तः सन्ति।